रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगागिनीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगागिनीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगागिनीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगागिनीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगागिनीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम्
रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम्
रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकामफलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकामफलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकामफलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकामफलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकामफलं प्रदाम्
रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशाङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशाङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशाङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशाङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशाङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम्
रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं शुभं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकाम फलं प्रदाम्
रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकामफलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकामफलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकामफलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकामफलं प्रदाम् रक्तवर्णां चतुर्भुजां त्रिनेत्रां चन्द्रशेखरां गजस्यां चन्द्ररोगिणीं पाशङ्कुशधारं वरदाभयकारं देवीं गणेशान्कस्थितां परं देयद्विनायकीं देवीं सर्वकामफलं प्रदाम्